नीयते सुप्रभाजिनयतिष्ठन् जलजिरं जलुष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम् रेखा पुरुषा सहस्राक्षः सहस्रपाद शवोमिगुं सर्वतिष्पृत्वादिशाङ्गुलं पुरुषेदगुं सर्वं चतुर्थं चवाभ्यम् उदामृतशेषानो जधन्नेन तिरोहति एतावान् समयमातो च पुरुषा पादोष विश्वभूतानि त्रिपादस्यात्रभङ्गिभिः कृपादूर्ध्वदैत्यपुरुषः पादोषेयावतुनः ततोऽभ्यग्वन् विक्रामशासनानशने अभिततोऽभ्यराडजायत विराजो अधिपुरुषः तस्मातो अधिरजतपश भूमिमतो पुरः तस्माद्दिनः सर्वभूतः सम्प्रतं प्रगदाज्यं वसुस्तासक्रियं वाययानायन्यास्तजे तस्माद्दिनः सर्वभूतानि च सामान्ये छन्दगुप्ये तस्मादजायते तस्मादस्वा अजायन्त ये केचो भयादतः गावो अजग्निये तस्माज्जाता अजावया तञ्जग्नम्बरीक प्रौचन् पुरुषं जातमकृतः तेन देवा अजयन्त साध्यारिगजये यत्पुरुषं व्यदतो कतिजाभ्यकल्पयन्नामुखं किमशासीत् किं बाहो किमोरो पादौ चेते ब्राह्मणो शीतबाहुराजन्यः कृतः अजायतो चन्द्रमा मनसो जातचक्षुः सूर्यो अजायतो सूत्राद्वायुसप्राणस्य मुखः अजायतो नाभ्यायासीदन्तरिक्षपुंसेनो देवो नमवर्तता प्रजावो मृत्युषा श्रोत्रान्तता लोकान् देवाजिग्नवतन्मत वसन्तो शासीदाजङ्ग्रीग्महिमा शरदवीः शब्दसमिधः कृतः देवाजिग्नवतन्मानम् अवदनन् पूर्वं पशुं माजनेन निगमय देवदेवासानि धर्माणि प्रथमान्यासन्नातेन सचन्तपूर्वे साध्याः सन्तिदेवा अजः सम्प्रतः प्रतपैरसा विश्वकर्मणः समवर्तताग्रे रसदुषा बिन्दुप्रमेद्यम् मर्तदेवा त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमान्तवर्णं तमसा वारसादा तमेव विदधातिमतिर्नान्याभित्तेन